एकादश स्कन्धः अतैकोनत्रिंशोऽध्यायः 29th chapter. उद्धव उवाच सुदुश्चरामि मामन्ये योगचर्यामनात्मनः यताञ्जसा पुमान् सिद्ध्येत् तन्मे ब्रूहि अञ्जसाच्युत। प्रायशः पुण्डरीकाक्ष युञ्जन्तो योगिनो मनः विषीदन्त्य समादानात् मनो निग्रहकर्षिताः अतात आनन्ददुघं पदाम्बुजम् हंसाः श्रयैरन्तरविन्दलोचना सुखं नु विश्वेश्वर योगकर्णभिस्त्वन्नाययामि विगता न मानिनः अथानन्ददुघं पदाम्बुजम् किं चित्रमच्युत तवैतदशेष बन्धो दासेषु अनन्यशरणेषु यदात्मसात्मम् यो रोचयत् सह मृगैः स्वयमीश्वराणाम् श्रीमत्किरीटतटपीडितपादपीठः किं तन्त्वाखिलात्पदयितीश्वरमाश्रितानाम् सर्वार्थदं स्वकृतविद्विसृजेत को नु को वा भजेत् किमपि विस्मृतयेनुभूत्यै
किमपि विस्मृतहेणुभूते किं वा भवेन्न तव पादरजोजुषाम्नः भवेन तव पादरजोजुषाम्नः किं वा भवेन तव पादरजोजुषाम्नः तं त्वाखिलात्मदजितेश्वरमाश्रयाणां सर्वार्थदं सफलदन्निसृजेतको नो को वाहरे किमपि विस्मृतहेणुभूते किं वा भवेन तव पादरजोजुषाम्नः नैवोपयन्त्यपचितिं कवयस्तवेश ब्रह्मायुषापि कृतं वृद्धमुदस्मरन्तः योऽन्तर्बहिस्तनुभृताम् अशुभं विधुन्वन् आचार्य चैत्यवपुषा स्वगतिं व्यनक्ति ब्रह्मायुषामिकृतबुद्धमुदस्मरन्तः योऽन्तर्बहिस्तनुभृतामशुभं विधुन्वन् आचार्यचैत्यवपुषा स्वगतिं व्यनक्ति श्रीशुक उवाच इत्युद्धवेनात्यनुरक्तचेतसा पृष्टो जगत्क्रीडनकः स्वशक्तिभिः गृहीतमूर्तित्रय ईश्वरेश्वरो जगाद सप्रेम मनोहरस्मितः श्रीशुक उवाच पृष्ठो गृहीतमोर्मित्रयैश्वरेश्वरो जगाद सप्रेम मनोहरस्मितः श्रीभगवानुवाच अन्तते कथयिष्यामि मम धर्मान् सुमङ्गलान् यान् श्रद्धया चरन् मर्त्यः मृत्युञ्जयति दुर्जयम् श्रीभगवानुवाच अन्यते कथयिष्यामि मम धर्मान् सुमङ्गलान् यान् श्रद्धया शरणमत्याः मृत्युञ्जयति दुर्जयम् कुर्यात् सर्वाणि कर्माणि मदर्थं शनकैः स्मरन् सर्वाणि कर्माणि मदर्थं शनकैः स्मरन् कुर्यात् सर्वाणि कर्माणि मदर्थं शनकैः स्मरन् मयि अर्पितं मनश्चित्तः मद्धर्म आत्ममनोरतिः सर्वाणि कर्माणि मदर्थं शनकैः स्मरन् मयि अर्पितमनश्चित्तः धर्म आत्ममनोरतिः तेषान् पुण्यान् आश्रयेत मद्भक्तैः साधुभिः श्रितान्
देवासुरमनुष्येषु मद्भक्ताश्चरितानि च देवासुरमनुष्येषु मद्भक्ताश्चरितानि च देवासुरमनुष्येषु मद्भक्ताश्चरितानि च देशान् पुण्याश्रयेत मद्भक्ते साधुविष्टाने देवासुरमनुष्येषु मद्भक्ताश्चरितानि च पृथक् सत्रेण वा मह्यं पर्वयात्रा महोत्सवमान् सत्रेण वाक्यं पर्वयात्रा महोत्सवान् पृथक् सत्रेण वाक्यं पर्वयात्रा महोत्सवान् पारयेद् गीतनृत्याद्यैः महाराज विभूतिभिः पारयेद् गीतनृत्याद्यैः महाराज विभूतिभिः पारयेद् गीतनृत्याद्यैः महाराज विभूतिभिः पृथक् सत्रेण वाक्यं पर्वयात्रा महोत्सवान् पारयेद् गीतनृत्याद्यैः महाराज विभूतिभिः मामेव सर्वभूतेषु बहिरन्तरपावृतम् सर्वभूतेषु बहिरन्तरपावृतम् मामेव सर्वभूतेषु बहिरन्तरपावृतम् ईक्षेत आत्मनि च आत्मानं यथाखम् अमलाशयः ईक्षेत आत्मनि च आत्मानं यथाखममलाशयः ईक्षेत आत्मनि च आत्मानं यथाखममलाशयः मामेव सर्वभूतेषु बहिरन्तरपावृतम् ईक्षेत आत्मनि च आत्मानं यथाखममलाशयः इति सर्वाणि भूतानि मद्भावेन महाद्युते सर्वाणि भूतानि मद्भावेन महाद्युते सर्वाणि भूतानि मद्भावेन महाद्युते सभाजयन्मन्यमानः ज्ञानं केवलमाश्रितः सभाजयन्मन्यमानः ज्ञानं केवलमाश्रितः सभाजयन्मन्यमानः ज्ञानं केवलमाश्रितः इति सर्वाणि भूतानि भावेन महाद्युते सभाजयन्मन्यमानः ज्ञानं केवलमाश्रितः ब्राह्मणे पुल्कसीस्तेने ब्रह्मण्यर्के स्फुलिङ्गके ब्राह्मणे पुल्कसीस्तेने ब्रह्मण्यर्के स्फुलिङ्गके ब्राह्मणे पुल्कसीस्तेने ब्रह्मण्यर्के स्फुलिङ्गके अक्रूरे क्रूरके चैव समदृक् पण्डितो मदः अक्रूरे क्रूरके चैव समदृक् पण्डितो मदः अक्रूरे क्रूरके चैव समदृक् पण्डितो मदः ब्राह्मणे पुल्कसीस्तेने ब्रह्मण्यर्के स्फुलिङ्गके अक्रूरे क्रूरके चैव समदृक् पण्डितो मदः नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतो चिरात् स्पर्धासूयातिरस्काराः साहङ्कारा वियन्तिः विसृज्य स्मयमानान् स्वादृशं व्रीडां च दैहिकी स्मयमानान् स्वादृशं व्रीडां च दैहिकी स्मयमानान् स्वादृशं व्रीडां च दैहिकी प्रणमे दण्डवद्भूमौ आश्वचाण्डालगोखरम् प्रणमे दण्डवद्भूमौ आश्वचाण्डालगोखरम् प्रणमे दण्डवद्भूमौ आश्वचाण्डालगोखरम् विसृज्य स्मयमानान् स्वादृशं व्रीडां च दैहिकी प्रणमे दण्डवद्भूमौ आश्वचाण्डालगोखरम् यावत् सर्वेषु भूतेषु मद्भावो नौपजायते सर्वेषु भूतेषु मद्भावो नोपजायते यावत् सर्वेषु भूतेषु मद्भावो नोपजायते
वाङ्मनः वृत्तिभिः सर्वं ब्रह्मात्मकं तस्य विद्ययात्ममनीषया परिपश्यन्नुपरमेत् सर्वतो मुक्तसंशयः सर्वं ब्रह्मात्मकं तस्य विद्ययात्मनीषया परिपश्यन्नुपरमेत् सर्वतो मुक्तसंशयः अयं हि सर्वकल्पानां सदृशीनो मतो मम सर्वकल्पानां सदृशीनो मतो मम अयं हि सर्वकल्पानां सदृशीनो मतो मम मद्भावः सर्वभूतेषु मनोवाक्काय वृत्तिभिः न हि अंग उपक्रमे ध्वंसः मद्धर्मस्य उद्धवान्दपि मया व्यवसितः सम्यक् निर्गुणत्वादनाशिषः यो यो मयि परे धर्मः कल्प्यते निष्फलाय चेत् तदा यासो निरक्तस्यात् भयादेरिव सत्तम एषा बुद्धिमता बुद्धिः मनीषा च मनीषिणा यत्सत्यम् अनृतेन इह मर्त्येनाप्नोति मामृतम् एष ते अभिहितः कृत्स्नः ब्रह्मवादस्य संग्रहः समासव्यास विधिना देवानामपि दुर्गमः अभीक्षशस्ते गतिदं ज्ञानं विस्पष्टयुक्तिमत् एतद्विज्ञाय मुच्येत पुरुषो नष्ट संशयः
तव पृष्टं मयि तद् अपि धारयेत् सनातनं ब्रह्म गुह्यं परं ब्रह्माधिगच्छति श्री हरये नमः श्री हरये नमः श्री हरये नमः स्मरणं